జరుగుతుంది. భక్తులందరూ కూడా ఆలయానికి విచ్చేసి ఈ యొక్క కార్యక్రమాలలో పాల్గొని అమ్మవారి యొక్క కృపకు పాత్రలు కావాల్సిందిగా తెలియజేస్తున్నాము. శ్రీమాత్రే నమః. ఓం योगेश्वर कृष्ण यत्र नित्यं प्रजापति शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां कृतेस्तु भगवान् मङ्गलायतनो हरिः याभस्तेषां जयस्तेषां गुरस्तेषां नमः अनन्तरभिष्टाभ्यां नमः श्रीसीतारामाभ्यो नमः सर्वेभ्यो महाजनेभ्यो भागवतेभ्यो नमः. आदयमानसस्तौच प्रक्षाल्य आचर्यं ओम शिवाय नमः अनन्ताय नमः गोविन्दाय नमः. पुनः स्तौच प्रक्षाल्य ओम केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः. पुनः स्तौच प्रक्षाल्य ओम केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः रामाय नमः श्रीधराय नमः श्रीकेशाय नमः भक्तलाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः विरुद्धाय नमः पुरुषोत्तमाय नमः अदोक्षिताय नमः नारसिंहाय नमः नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः. अक्षतु తీసుకోండి. అక్షతలు వాసుదేవునికి उत्तिष्ठन्तमोदनिशाचार्यते भूमिभारकार्यते शामरोधेन ब्रह्मकर्म समारभे पట్టుకొని ప్రాణాయామం చేయండి. ఓం ఓం భవః గౌరః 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 ఓం సత్యం ఓం తత్సవితుర్వరే నింబర్గాధేయస్య ధీమహి ధియో యో నః ప్రచోదయాత్ ఓం నమో జ్యోతిః తత్కలం భగవద్భవస్వరోం. అక్షతలు తీసుకోండి. అభిషేకం కరిష్యే ఆదో యజమానస్యానాం గోత్రోద్భవస్యాం देवेन्द्रगोत्रोद्भवस्यां रामकृष्णभवानां अस्माकं क्षेम स्थैर्य धैर्य वीर्य विजय अभय गृहे विद्या उद्योग व्यापार दिनदिनाभिवृद्ध्यर्थम् अखण्डलक्ष्मी स्थिरनिवास सिद्ध्यर्थे देवी शरन्नवरात्रि कलशं पुष्पाक्षतैरभ्यर्च्य कलशं पुष्पाक्षतैरभ्यर्च्य कलशोपरि कलशं पुष्पाक्षतैरभ्यर्च्य कलशोपरि हस्तनिधाय कलशस्य मुखे विष्णुः कण्ठे रुद्रसमाश्रितः मूले तत्रस्थितो ब्रह्ममध्ये मातृनाशिकाक्षौदसागर सर्वे सप्तद्वीपावसुन्धरा ऋग्वेदो यजुर्वेदो सामवेदो अथर्वणः अङ्गैस्तभीता सर्वे कलशं कुसुमाश्रिताः ॐ मा कलशे सदापि पवित्रे परिशिष्यते उक्थैर्यज्ञेषु वर्तते आपो वा इदं सर्वं विश्वभूतान्यापो प्राणापापो पशुवापो अन्नमापो अमृतमापो सम्राणापो विराणापो स्वराणापो दत्ताविद्यापो ज्योतिर्गस्यापो जगस्यापो सत्यमापो सर्वा देवता आपो भवतो स्वरापो ॐ यज्ञां दैवमात्मानं सर्वं सम्प्रोक्ष्य पूजा सामग्री पूजा सामग्री తర్వాత చేతిలో తీసుకోండి. ముందుగా గణపతి మనసులో తెచ్చుకోండి. కళ్ళు మూసుకొని అక్కడ స్వామి మనసులో తెచ్చుకొని అక్కడ కూర్చోబెట్టినట్టుగా భావన చేస్తుండండి. ఓం గణాన్వగణపతి గంభీరామహే గంగవీనామహస్తవం జ్యేష్ఠానం బ్రహ్మణస్పతిం సమర్పయామి పాదయోపాత్రం
गणाध्यक्षाय नमः बालचन्द्राय नमः गजाननाय नमः वक्रतुण्डाय नमः शूर्पकर्णाय नमः हिरण्यवाय नमः स्कन्दपूर्वजाय नमः सर्वसिद्धिप्रदायकाय नमः श्री विविधपरिमलपत्रपुष्पाक्षराय समर्पयामि धूपमाग्रापयामि ईश्वराय भागवत्यं हरिं पुत्रादमदिव्यानामाधन्नापात्रज्ञयन्तदेवाः वनस्पत्यो भवेद्वेनानागन्धे सुसंविदः आग्रेयं सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाग्रापयामि प्रत्यक्षदीपं दर्शयामि नैवेद्यं समर्पयामि Gracias.
सूर्य अरिष्टेतु संप्राप्ते सूर्य पूजांच कारये सूर्य ध्यानम जपाकसमसंकाशंकाश्यमेयं महातिथिं तमोरिं सर्वपापज्ञं प्रददोऽस्मि दिवाकरम् ओम भर्गवस्वः सूर्यग्रहे चागच्छा सूर्यग्रहं रक्तवर्णं रक्तगन्धं रक्तपुष्पं रक्तमाल्यां भरतरं रक्तच्छत्रध्वजपदाकादिशोभितं दिव्यरसमारूढं मेरुप्रदक्षिणे गौर्वाणं रामभुगं रूपेण सूर्यग्रहमावाहयामि स्थापयामि पूजयामि तदन्ता चन्द्रग्रहं चंद्र अरिष्टेतु संप्राप्ते चंद्र पूजार्चनं प्रवक्ष्यामि मनः पीडोप शान्तये ओम भूर्भुवस्वः चंद्रग्रहे चागच्छा चंद्रग्रहं श्वेतवर्णं श्वेतगन्धं श्वेतपुष्पं श्वेतमाल्यां फलधरं श्वेतच्छत्रध्वजपदाकादिशोभितं दिव्यरसमारूढं मेरुप्रदक्षिणे गौर्वाणं शाश्वतवाहनं प्रत्यान्मुखं द्विभुजं दण्डधरं यमदेश्याधिपतिम् आत्रेयसगोत्रं सौम्यसंवत्सरे कार्तीकमासे शुक्लपक्षे पौर्णम्यां हिन्दुवासरे कृतिका नक्षत्रजातं कर्काटकराशि दास्यादिपतिग्रहणोक्तिज्योत्कान्तिसमप्रभं कुमारं शक्तिहस्तन्तं मङ्गलं प्रणवाम्यहम् ओम भूर्भुवस्वः अंगारकग्रहे चागच्छा अंगारकग्रहं रक्तवर्णं रक्तगन्धं रक्तपुष्पं रक्तमाल्यां फलधरं रक्तच्छत्रध्वजपदाकादिशोभितं दिव्यरसमारूढं मेरुप्रदक्षिणे गौर्वाणं मेषवाहनं दक्षिणाभिमुखं चतुर्भुजं गजशूलग्रहम् सौम्यं सौम्यगुणोपेतं तद्भुतं प्रणमाम्यहम् ओम भूर्भुवस्वः बुधग्रहे चागच्छा बुधग्रहं पीतवर्णं पीतगन्धं पीतपुष्पं पीतमाल्यां फलधरं पीतच्छत्रध्वजपदाकादिशोभितं दिव्यरसमारूढं मेरुप्रदक्षिणे गौर्वाणं सिंहवाहनमुदन्मुखं नयतदेश्यादिचतुर्भुजं रक्तचर्मां तदधरं भाद्रैसगोत्रम् आङ्गिरसंवत्सरे मार्गशीर्षमाशुक्लपक्षे सप्तम्यां सौम्यवासरे पूर्वाभाद्रनक्षत्रे गुरु पूजाञ्च कारये गुरुध्यानं प्रवक्ष्यामि पुत्र पीडोप शान्तये देवानां च ऋषीणां च गुरुकाञ्चन सतिभवबुद्धिमन्तोऽग्रलोकेशं तं नमामि बृहस्पतिम् ओम भूर्भुवस्वः बृहस्पतिग्रहे चागच्छा बृहस्पतिग्रहं पीतवर्णं पीतगन्धं पीतपुष्पं पीतमाल्यां फलधरं पीतच्छत्रध्वजपदाकादिशोभितं दिव्यरसमारूढं मेरुप्रदक्षिणे गौर्वाणं पूर्वाभिमुखपद्मासनस्थं चतुर्भुजं गन्धक्षामालधारणं सिद्धद्वीपदेश्यादिपतिम् आङ्गिरसगोत्रम् आङ्गिरसनामसंवत्सरे वैशाखमासुक्लपक्षे एकादश शुक्रग्रहम् शुक्र अरिष्टेतु संप्राप्ते शुक्र पूजाञ्च कारये शुक्रध्यानं सर्वशास्त्र प्रवक्तारं भार्गवं प्रणमाम्यहम् ओम भूर्भुवस्वः शुक्रग्रहे चागच्छा शुक्रग्रहं श्वेतवर्णं श्वेतगन्धं श्वेतपुष्पं श्वेतमाल्यां फलधरं श्वेतच्छत्रध्वजपदाकादिशोभितं दिव्यरसमारूढं मेरुप्रदक्षिणे गौर्वाणं पूर्वाभिमुखपद्मासनस्थं चतुर्भुजं गण्डक्षामाजटवल्कधारणं काम्बोजदेश्यादिपतिं भार्गवसगोत्रं पार्थिवसंवत्सरे श्रावणमासुक्लपक्षे अष्टम्यां भृगुवासरे स्वाति नक्षत्रजातं तुलावृषभास्यादिपतिं सुखासीनं पत्नीपुत्रपरिवारसमेतं ग्रहमण्डले प्रविष्टमस्मिन् तत्करणे सूर्यग्रहस्य प्राग्भागे पंचकोणाकारमण्डले स्थापिते शनि पूजाञ्च कारये शनिध्यानं प्रवक्ष्यामि प्राणि पीडोप शान्तये नीलाञ्जनसमाभासं रविपुत्रं विमात्रं छायामार्ताण्डसम्भूतं तं नमामि शनिश्चरम् ओम भूर्भुवस्वः शुक्लपक्षे नवम्यां स्थिरवासरे भरणी नक्षत्रजातं मकरकुम्भरास्यादिपतिं सुखासीनं पत्नीं ओम भूर्भुवस्वः राहुग्रहे च आगच्छा राहुग्रहं नीलवर्णं नीलगन्धं नीलपुष्पं नीलमाल्यां फलधरं नीलच्छत्रध्वजपदाकादिशोभितं दिव्यरसमारूढं मेरुप्रदक्षिणे गौर्वाणं सिंहासनैर्मुखं शूलपनस्तं चतुर्भुजं करणावक्त्रं खड्गचर्माम्बरधरं पैडासगोत्रं भाद्रपदेश्यादिपतिं राक्षसनामसंवत्सरे भाद्रपदमासे कृष्णपक्षे तस्यां भानुवासरे विशाखनक्षत्रजातं सिंहराशिपतिं केतु अरिष्टेतु संप्राप्ते केतु प्रणमाम्यहम् ओम भूर्भुवस्वः केतुग्रहे च आगच्छा केतुग्रहं चित्रवर्णं चित्रगन्धं चित्रपुष्पं चित्रमाल्यां फलधरं चित्रच्छत्रध्वजपदाकादिशोभितं दिव्यरसमारूढं मेरुप्रदक्षिणे गौर्वाणं प्रजासनस्थं दक्षिणाभिमुखं अन्तर्वेददेश्यादिपतिं
विवाहं प्रदातुं दिवनिगोत्रं राक्षसनाम संवत्सरे चैत्रमासे कृष्णपक्षे तृतीयस्यां विधुवासरे रेवती नक्षत्रयां कर्काटकराशिं सिंहासने ग्रहमण्डले पुष्पस्मिन् अधिकरणे सूर्यग्रहस्य वायुविभागे विराकारमण्डले स्थापिता वत्सलोह प्रतिमारूपेण केतुग्रहमावाहयामि स्थापयामि पूजयामि आवाहनश्री आदित्यानमोदहविरदायै नमः गुणस्य सकलदोषानिवारणपरिहारसिद्ध्यन्ते सकलग्रहपीडनिवारणपरिहारसिद्ध्यन्ते आदित्यानमग्रहाराधन पूजां समर्पयामि तदङ्गा पितृपरिहाराधनं करिष्ये अक्षतपुष्पाలు తీసుకోండి ఆ కలశంలో ओम इमं मे प्रणस्वदेहवामध्यात्मयात्मानस्यरातके ओम करिष्ये ओम शांति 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 योते विश्वरसमवृष्णियं भवावाजस्य संगते ओम आप्यायस्वदमे कृते विश्वरसमवृष्णियं भवावाजस्य संगते श्री अन्नपूर्णदेव्यै नमः क्षीरेण स्नगयामि ओम धवित्रागन्नाकारयं विष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरत्राण आयगं पितारिषद ओम श्री अन्नपूर्णदेव्यै नमः रत्नेन स्नपयामि कथंग आद्यं त्वच्चित्रेण पवित्रेण सूर्यस्य रश्मिभिः श्री अन्नपूर्णदेव्यै नमः आद्येन स्नपयामि हृदयते मदक्षयन्ति सिन्धवः माध्वीरस्सन्तोषधीः मधुनक्तामुदोषसि मधुमात्पार्थिवगम्बरः मदद्यारस्तनः पितः मधुमान्नो वनस्पते मधुमानम् अस्तु सूर्यः माध्वीर्गावो भवन्तुनः अथ शर्करम् स्वाधूपवस्वधिव्याय जन्मने स्वाधर्मित्राय सुहारीतुनाम्ने स्वाधर्मित्राय वरुणाय वायवे बृहस्पते मधुमागम् अदाभ्यः श्री अन्नपूर्णदेव्यै नमः या फलनीर्या फलपुष्पायाश्च पुष्पिनी बृहस्पति प्रसादास्तानो मन्दिन्द्रगम्मसः श्री अन्नपूर्णदेवतायै नमः ओम शांति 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 आकाहिष्ठाय सुनवाम सोममराति यतो निदहाति वेदः सनः पर्षदति दुर्गानि विश्वानावेव
सिन्धं दुरितात्यग्निः वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्याय संयोः जगति दुर्गानि विश्वा श्यामा देव अतिदुरितात्यग्निः प्रत्याशिकमेभ्य अध्वरेषुना सत्सहोत्तानं यस्य सत्सि स्वाञ्चाग्नेतनवं विप्रयस्वाभ्यं च सौभागमयजस्व गोभिर्जुष्टमयजनिषिक्तं तवेन्द्र विष्णोरणसञ्चलेमा नागस्य वृष्टमभिवासं हासनो वैष्णवे लोक इह मादयन्ताम् भवस्तानभूर्थे दधाचना महेरणाय रक्ष्यते योगशिवैरिव मातरः तस्मात् अरङ्घमामवो यस्य అభిచీర పట్టుకొని తమ అమ్మవారికి నమస్కారం చేసేసి అభిచీర పట్టుకొని ओम अन्नपूर्णाय नमः ओम शिवाय नमः ओम देव्यै नमः ओम भीमाय नमः ओम पुष्टे नमः ओम भवान्यै नमः ओम विष्णुदेवयै नमः ओम ब्रह्मादिदेवयै नमः ओम गणेशदेवयै नमः ओम शक्त्यै नमः ओम कुमारदेवयै नमः ओम शुभाय नमः ओम भोगप्रदाय नमः ओम भगवत्यै नमः ओम भक्ताभिप्रदाय नमः ओम कवरोगहराय नमः ओम भव्याय नमः ओम विभ्राय नमः ओम परमंगलाय नमः ओम भवान्यै नमः ओम सिद्धराय नमः ओम गौर्यै नमः ओम साधुसिद्धकलाधराय नमः ओम जालांशै नमः ओम व्यासिन्यै नमः ओम आद्याय नमः ओम कल्याणनिलयाय नमः ओम रुद्राय नमः ओम कमलासनाय नमः ओम शिवप्रदाय नमः ओम पीनपयोधराय नमः ओम अम्बाय नमः ओम संहारमदन्यै नमः ओम शिवाय नमः ओम शुभशोभाग्यदायिन्यै नमः ओम शिवराय नमः ओम विनयाय नमः ओम सत्ये नमः ओम पुण्डरीकहराय नमः ओम पूर्णाय नमः ओम पुण्यदाय नमः ओम पुण्यरूपिण्ये नमः ओम मायातीताय नमः ओम श्रेष्ठमायाय नमः ओम श्रेष्ठधर्मवन्दिन्ये नमः ओम अमृतये नमः ओम संगरहिताय नमः ओम सृष्टिहेतवे नमः ओम कवटिन्ये नमः ओम निस्तुत्याय नमः ओम महाभगवत्यै नमः ओम रक्षाय नमः ओम भाक्षध्वजैकासिन्यै नमः ओम स्वासदात्रे नमः ओम सावित्रे नमः ओम सदाशिवकुटुम्बेन्यै नमः ओम नित्यसुन्दर अर्धाय नमः ओम श्रीदान्तरक्षणाय नमः नानाविधपरिमलपत्रपुष्पाक्षरान् समर्पयामि धूपमाग्रापयामि ఇది కార్యక్రమం అంతా కూడా మనకి యూట్యూబ్లో వస్తుంది BLKPTV అని ओम मूर्धां देव अरविन्दुर्जावैति स्वानरोजाय ध्यानमग्निः कविगुं सम्प्राजयते जनानां सन्नापात्रं जयन्तदेवाः
स्वसिद्धोर्भयं वयं दोर्वाणस्यामहे परस्पत्यो फलैर्वेनागतै सुनोक्तिनः आत्मैकं सर्वदेवानां धूपोऽयं प्रतिपद्यतां धूपमाग्रापयामि श्री अन्नपूर्णदेवतायै नमः प्रत्यक्षदीपं दर्शयामि यानि कानि च पापानि जन्मान्तरस्प्रदानि प्रणश्यन्ति प्रदक्षिणं पदे पदे पापोऽहं पापकर्माणां पापात्मा पापसम्भवा राहि मां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वरी तरुणमन्त्रहीनं प्रियाहीनं भक्तिहीनं परमेश्वरी